श्रीमद् आंजनेय अष्टोत्तर शतनाम स्तोत्रम्। श्री गणेशाय नमः। ओम मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ओम आंजनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्या तत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्माशस्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुयात् नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्या तत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः
अंजनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीता समेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम्
यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीं वामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्माशस्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः
चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षहंता कंचनाभः पंचवक्त्रो महातपः लंकिनी भंजनः श्रीमान् सिंहिका प्राणभंजनः गंधमादन शैलस्तो लंकापुरविदाहकः सुग्रीव सचिवो धीरः सीरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः कवलीकृतमारतंड मंडलो विजितेन्द्रियः राम सुग्रीव संधाता महारावण मर्दनः स्फटिकाभो वागधीशो नव्याकृति पंडितः चतुर्बाहु दीनबंधुर महात्मा भक्तवत्सलः संजीवन्नगाहर्ता सुग्रीव वामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सतकण्ठ मदाभृत योगी राम कथालोलः सीतान्वेषण पंडितः वज्रद्रष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघ ब्रह्मास्त्र निवारकः पार्थध्वजाग्र संवासी सरपंजर भेदकः दश बाहुलोर्क पूज्यो जामवत् प्रीतिवर्धनः सीता समेत श्रीराम भद्र पूजा धुरंधरः इत्येव श्री हनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ओम आंजनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्ध विमुक्ता च रक्षो विध्वंसककारकः परविद्या परिहारः परशौर्य विनाशनः परमन्त्र निराकर्ता परयन्त्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजात द्रुमूलस्थः सर्वमंत्र स्वरूपवान् सर्वतंत्र स्वरूपी च सर्वयंत्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्या संपत्प्रदायकः कपिसेनानायकस्य भविष्य चतुराननः कुमार ब्रह्मचारी च रत्नकुंडल दीप्तिमान् संचलद्दाल सन्नद्ध लंब मानसिकोज्वलः गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः कारागृह विमुक्ता च श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोक निवारकः अंजनागर्भ संभूतो बालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलान्तकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षहंता कंचनाभः पंचवक्त्रो महातपः लंकिनी भंजनः श्रीमान् सिंहिका प्राणभंजनः गंधमादन शैलस्तो लंकापुरविदाहकः सुग्रीव सचिवो धीरः सीरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाकपूजितः कवलीकृतमारतंड मंडलो विजितेन्द्रियः राम सुग्रीव संधाता महारावण मर्दनः स्फटिकाभो वागधीशो नव्याकृति पंडितः चतुर्बाहु दीनबंधुर महात्मा भक्तवत्सलः संजीवन्नगाहर्ता सुग्रीव वामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सतकण्ठ मदाभृत योगी राम कथालोलः सीतान्वेषण पंडितः वज्रद्रष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघ ब्रह्मास्त्र निवारकः पार्थध्वजाग्र संवासी सरपंजर भेदकः दश बाहुलोर्क पूज्यो जामवत् प्रीतिवर्धनः सीता समेत श्रीराम भद्र पूजा धुरंधरः इत्येव श्री हनुमतो नाम्ना अष्टोत्तरं शतम् यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ओम आंजनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता
देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कवलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीववामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान्
सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसककारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकस्य भविष्यचतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्दालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता कञ्चनाभः पञ्चवक्त्रो महातपः लङ्किनीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शिरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन्नगाहर्ता सुग्रीवामी दृढव्रतः कालमेनी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सतकण्ठमदाभृत् योगी राम कथालोलः सीतान्वेषणपण्डितः वज्रद्रष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जामवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येव श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठे शृणुया नित्यं सर्वकामान् वाप्नुयात्। इति श्रीहनुमदष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।